अथ सप्तत्रिंशत्तमं दशकम् सान्द्रानन्दतनोहरेननुपुरा दैवासुरे संगरे त्वत्कृत्ता अपि कर्मशेषवशतो एतेन याता गतिम् तेषां भूतलजन्मनां दितिभुवां भारेण दूरार्दिता भूमिः प्राप विरिञ्चमाश्रितपदं देवैः पुरैवागतैः हा हा दुर्जन भूरिभारमथितां पाथो निधौ पातु कामेतां पालय हन्त मे विवशतां संपृच्छ देवानिमान् इत्यादि प्रचुर प्रलाप विवशामालोक्य धाता महीं देवानां वदनानि वीक्ष्य परितो दध्यौ भवन्तं हरे ऊचे चाम्बुज भूरमूनयिसुराः सत्यं धरित्र्या वचः नन्वस्या भवतां च रक्षणविधौ दक्षो हि लक्ष्मीपतिः सर्वे सर्वपुरःसरावयमितो गत्वापयो वारिधिं नत्वा तं स्तुमहे जवादिति ययुः साकं तवाकेतनम् ते मुग्धानिलशालिदुग्धजलधेस्तीरङ्गता सङ्गताः यावत्त्वत्पदचिन्तनैकमनसस्तावत् स पाथोजभूः त्वद्वाचं हृदये निशम्य सकलानानन्दयन्नोचिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदा कर्ण्यतां जाने दीनदशामहं दिविशदां भूमेश्च भीमैर्नृपैस्तक्षेपाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मत्सेवार्थमिति त्वदीयवचनं पाथोजभूरुचिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापितस्वान्तेष्वीशगतेषु तावक कृपापीयूष तृप्तात्मसु विख्याते मथुरापुरेखिल भवत्सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मजः उद्वाहावसितौ तदीयसहजः कंसोऽथ सम्मानयन्नेतौ सूततया गतः पथिरथे व्योमोत्थया त्वद्गिरा अस्यास्त्वामतिदुष्टमष्टमसुतो हन्तेति हन्तेरितः सन्त्रासात् स तु हन्तुमन्तिकगतां तन्वीं कृपाणीमधात् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोथयातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा तावत्त्वन्मनसैव नारदमुनिः प्रोचे स भोजेश्वरं यूयं नन्वसुराः सुराश्च यदवो जानासि किं न प्रभो मायावी सहरिर्भवद्वधकृते भावी सुरप्रार्थनादित्या कर्ण्य यदूनदूधुनदसं शौरेश्च सूनूनहन् प्राप्ते सप्तमगर्भतामहिपतौ त्वत्
प्रेरणान्मायया नीते माधवरोहिणीं त्वमपि भोः सच्चित्सुखैकात्मकः देवक्या जठरं विवेशिथ विभो संस्तूयमानः सुरैः सत्त्वं कृष्णविधूय रोगपटलीं भक्तिं परां देहि मे श्री हरये नमः।